ഓം നമ ശിവായ കാശീവിശ്വനം ഗംഗാതരംഗരമണീയ ജടാകലാപം ഗൗരീ നിരന്തര വിഭൂഷ്ടമഭാഗം നാരായണ മദാപഹാരം वाराणसीपुरपतिं पुरपतिं भज विश्वनाथम् वाचामगोचरमनेकगुणस्वरूपम् वागीशविष्णुसुरसेवितपादपीठं वामेन विग्रह वरेण कलत्रवन्तम् ी पुरपतिं भज विश्वनाथम् भूताधिपं भुजगभूषणभूषिताङ्गम् व्याघ्राजिनां भरदरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभय वरप्रदशूलपानिम् वाराणसीपुरपतिं भज विश्वनाथम् सीतां शुशोभितकिरीट विराजमानम् बालेक्षनातल विशोषित पञ्चबानम् नागादिपारचित बासुरकर्णपूरम् सि पुरपतिं भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजानाम् नागान्तकं धनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीनाम् वारानसी पुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयं नागात्मकं सकलनिष्कलमात्मरूपं वाराणसीपुरपतिं पुरपतिम् भज विश्वनाथम् आशां विहाय परिहृत्य परश निन्दां पापे रतिं च सुनिवार्य मनःसमाधौ आदाय हृत्कमलमध्यगतं प्रदेशं वाराणसीपुरपतिं भज विश्वनाथम् रहितं स्वजाना वैराग्य निलयं गिरिजा स्वजानानुरागम् वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं गरलाभिरामम् वाराणसीपुरपतिं पुरपतिं भज विश्वनाथम् वाराणसीपुरपते पुरपते स्तवनं शिवस्य व्याख्यातम् अष्टकमिदं पठते मनुष्या विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं साम्प्राप्य देवनिलये लभते च मोक्षम् विश्वनाथाष्टकमिदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते ॐ नमः शिवाय